शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदः स्युः शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदः स्युः शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदः स्युः शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदः स्युः शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदः स्युः शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदः स्युः शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदः स्युः शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदः स्युः शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि
तथा मे स्वस्तिरायुषि यथान्तरं न भेदः स्युः शिव राघव यस्तथा। शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदः स्युः शिव राघव यस्तथा। शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदः स्युः शिव राघव यस्तथा। शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदः स्युः शिव राघव यस्तथा। शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदः स्युः शिव राघव यस्तथा। शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदः स्युः शिव राघव यस्तथा। शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदः स्युः शिव राघव यस्तथा। शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदः स्युः शिव राघव यस्तथा। शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदः स्युः शिव राघव यस्तथा। शिवाय
विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः
यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिव राघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिव राघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिव राघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिव राघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिव राघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिव राघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिव राघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिव राघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिव राघव यस्तथा
विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदः स्युः शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदः स्युः शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदः स्युः शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदः स्युः शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदः स्युः शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदः स्युः शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदः स्युः शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदः स्युः शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः
यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिव राघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिव राघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिव राघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिव राघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिव राघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिव राघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिव राघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिव राघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिव राघव यस्तथा
विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः
यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिव राघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिव राघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिव राघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिव राघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिव राघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिव राघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिव राघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिव राघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिव राघव यस्तथा
विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः
यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिव राघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिव राघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिव राघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिव राघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिव राघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिव राघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिव राघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिव राघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिव राघव यस्तथा
विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः
यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिव राघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिव राघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिव राघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिव राघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिव राघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिव राघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिव राघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिव राघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णुरेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिव राघव यस्तथा
शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा शिवाय विष्णुरूपाय शिवरूपाय विष्णवे शिवस्य हृदयं विष्णुं विष्णुश्च हृदयं शिवः यथा शिवमयो विष्णु रेवं विष्णुमयः शिवः यथान्तरं न पश्यामि तथा मे स्वस्तिरायुषि यथान्तरं न भेदस्यु शिवराघव यस्तथा